औषधे चिन्तयेद्विष्णुम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे चक्रधरं देवम् प्रवासे च त्रिविक्रमाम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दम् सङ्कटे मधुसूदनाम् कानने नारसिंहं च पावके जलशायिनाम् जलमध्ये वराहं च पर्वते रघुनन्दनाम् गमने वामनं चैव सर्वकार्येषु माधवाम् षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते औषधे चिन्तयेद्विष्णुम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे चक्रधरं देवम् प्रवासे च त्रिविक्रमाम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दम् सङ्कटे मधुसूदनाम् कानने नारसिंहं च पावके जलशायिनाम् जलमध्ये वराहं च पर्वते रघुनन्दनाम् गमने वामनं चैव सर्वकार्येषु माधवाम् षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते औषधे चिन्तयेद्विष्णुम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे चक्रधरं देवम् प्रवासे च त्रिविक्रमाम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दम् सङ्कटे मधुसूदनाम् कानने नारसिंहं च पावके जलशायिनाम् जलमध्ये वराहं च पर्वते रघुनन्दनाम् गमने वामनं चैव सर्वकार्येषु माधवाम् षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते औषधे चिन्तयेद्विष्णुम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे चक्रधरं देवम् प्रवासे च त्रिविक्रमाम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दम् सङ्कटे मधुसूदनाम् कानने नारसिंहं च पावके जलशायिनाम् जलमध्ये वराहं च पर्वते रघुनन्दनाम् गमने वामनं चैव सर्वकार्येषु माधवाम् षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते औषधे चिन्तयेद्विष्णुम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे चक्रधरं देवम् प्रवासे च त्रिविक्रमाम् नारायणं तनुत्यागे
श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दम् सङ्कटे मधुसूदनां कानने नारसिंहं च पावके जलशायिनां जलमध्ये वराहं च पर्वते रघुनन्दनां गमने वामनं चैव सर्वकार्येषु माधवां षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते औषधे चिन्तयेद् विष्णुं भोजने च जनार्दनां शयने पद्मनाभं च विवाहे च प्रजापतिं युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमां नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दं सङ्कटे मधुसूदनां कानने नारसिंहं च पावके जलशायिनां जलमध्ये वराहं च पर्वते रघुनन्दनां गमने वामनं चैव सर्वकार्येषु माधवां षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते औषधे चिन्तयेद् विष्णुं भोजने च जनार्दनां शयने पद्मनाभं च विवाहे च प्रजापतिं युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमां नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दं सङ्कटे मधुसूदनां कानने नारसिंहं च पावके जलशायिनां जलमध्ये वराहं च पर्वते रघुनन्दनां गमने वामनं चैव सर्वकार्येषु माधवां षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते औषधे चिन्तयेद् विष्णुं भोजने च जनार्दनां शयने पद्मनाभं च विवाहे च प्रजापतिं युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमां नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दं सङ्कटे मधुसूदनां कानने नारसिंहं च पावके जलशायिनां जलमध्ये वराहं च पर्वते रघुनन्दनां गमने वामनं चैव सर्वकार्येषु माधवां षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते औषधे चिन्तयेद् विष्णुं भोजने च जनार्दनां शयने पद्मनाभं च विवाहे च प्रजापतिं युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमां नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दं सङ्कटे मधुसूदनां कानने नारसिंहं च पावके जलशायिनां जलमध्ये वराहं च पर्वते रघुनन्दनां
गमने वामनं चैव सर्वकार्येषु माधव षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते। औषधे चिन्तयेद् विष्णुं भोजने च जनार्दनं शयने पद्मनाभं च विवाहे च प्रजापतिं युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमां नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दं सङ्कटे मधुसूदनं कानने नारसिंहं च पावके जलशायिनां जलमध्ये वराहं च पर्वते रघुनन्दनं गमने वामनं चैव सर्वकार्येषु माधव षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते। औषधे चिन्तयेद् विष्णुं भोजने च जनार्दनं शयने पद्मनाभं च विवाहे च प्रजापतिं युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमां नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दं सङ्कटे मधुसूदनं कानने नारसिंहं च पावके जलशायिनां जलमध्ये वराहं च पर्वते रघुनन्दनं गमने वामनं चैव सर्वकार्येषु माधव षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते। औषधे चिन्तयेद् विष्णुं भोजने च जनार्दनं शयने पद्मनाभं च विवाहे च प्रजापतिं युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमां नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दं सङ्कटे मधुसूदनं कानने नारसिंहं च पावके जलशायिनां जलमध्ये वराहं च पर्वते रघुनन्दनं गमने वामनं चैव सर्वकार्येषु माधव षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते। औषधे चिन्तयेद् विष्णुं भोजने च जनार्दनं शयने पद्मनाभं च विवाहे च प्रजापतिं युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमां नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दं सङ्कटे मधुसूदनं कानने नारसिंहं च पावके जलशायिनां जलमध्ये वराहं च पर्वते रघुनन्दनं गमने वामनं चैव सर्वकार्येषु माधव षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते। औषधे चिन्तयेद् विष्णुं
भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमाम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दम् सङ्कटे मधुसूदनाम् कानने नारसिंहं च पावके जलशायिनाम् जलमध्ये वराहं च पर्वते रघुनन्दनाम् गमने वामनं चैव सर्वकार्येषु माधवाम् षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते औषधे चिन्तयेद्विष्णुम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमाम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दम् सङ्कटे मधुसूदनाम् कानने नारसिंहं च पावके जलशायिनाम् जलमध्ये वराहं च पर्वते रघुनन्दनाम् गमने वामनं चैव सर्वकार्येषु माधवाम् षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते औषधे चिन्तयेद्विष्णुम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमाम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दम् सङ्कटे मधुसूदनाम् कानने नारसिंहं च पावके जलशायिनाम् जलमध्ये वराहं च पर्वते रघुनन्दनाम् गमने वामनं चैव सर्वकार्येषु माधवाम् षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते औषधे चिन्तयेद्विष्णुम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमाम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दम् सङ्कटे मधुसूदनाम् कानने नारसिंहं च पावके जलशायिनाम् जलमध्ये वराहं च पर्वते रघुनन्दनाम् गमने वामनं चैव सर्वकार्येषु माधवाम् षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते औषधे चिन्तयेद्विष्णुम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमाम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे
दुःस्वप्ने स्मर गोविन्दम् सङ्कटे मधुसूदनम् कानने नारसिंहं च पावके जलशायिनाम् जलमध्ये वराहं च पर्वते रघुनन्दनाम् गमने वामनं चैव सर्वकार्येषु माधवाम् षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते औषधे चिन्तयेद्विष्णुम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे चक्राधरं देवम् प्रवासे च त्रिविक्रमाम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दम् सङ्कटे मधुसूदनम् कानने नारसिंहं च पावके जलशायिनाम् जलमध्ये वराहं च पर्वते रघुनन्दनाम् गमने वामनं चैव सर्वकार्येषु माधवाम् षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते औषधे चिन्तयेद्विष्णुम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे चक्राधरं देवम् प्रवासे च त्रिविक्रमाम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दम् सङ्कटे मधुसूदनम् कानने नारसिंहं च पावके जलशायिनाम् जलमध्ये वराहं च पर्वते रघुनन्दनाम् गमने वामनं चैव सर्वकार्येषु माधवाम् षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते औषधे चिन्तयेद्विष्णुम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे चक्राधरं देवम् प्रवासे च त्रिविक्रमाम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दम् सङ्कटे मधुसूदनम् कानने नारसिंहं च पावके जलशायिनाम् जलमध्ये वराहं च पर्वते रघुनन्दनाम् गमने वामनं चैव सर्वकार्येषु माधवाम् षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते औषधे चिन्तयेद्विष्णुम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे चक्राधरं देवम् प्रवासे च त्रिविक्रमाम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दम् सङ्कटे मधुसूदनम् कानने नारसिंहं च पावके जलशायिनाम् जलमध्ये वराहं च पर्वते रघुनन्दनाम् गमने वामनं चैव
सर्वकार्येषु माधवाम् षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते। औषधे चिन्तयेद्विष्णुम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे चक्रधरं देवम् प्रवासे च त्रिविक्रमाम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दम् सङ्कटे मधुसूदनाम् कानने नारसिंहं च पावके जलशायिनाम् जलमध्ये वराहं च पर्वते रघुनन्दनाम् गमने वामनं चैव सर्वकार्येषु माधवाम् षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते। औषधे चिन्तयेद्विष्णुम् भोजने च जनार्दनम् शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे चक्रधरं देवम् प्रवासे च त्रिविक्रमाम् नारायणं तनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्दम् सङ्कटे मधुसूदनाम् कानने नारसिंहं च पावके जलशायिनाम् जलमध्ये वराहं च पर्वते रघुनन्दनाम् गमने वामनं चैव सर्वकार्येषु माधवाम् षोडशैतानि नामानि प्रातरुत्थाय यः पठेत् सर्वपापविनिर्मुक्तो विष्णुलोके महीयते।